धारयामि आवाहयामि स्थापयामि पूजयामि रत्नसिंहासनं समर्पयामि स्थापयामि पूजयामि। हस्तयोः अर्घ्यं समर्पयामि पादारविन्दयोः समर्पयामि मुखेयामि समर्पयामि तव्यां समर्पयामि शुद्धोदकस्नानं समर्पयामि वस्त्रार्थम् अक्षतां समर्पयामि वस्त्रार्थम् अक्षतां समर्पयामि अलङ्करणार्थे भूमिर्धरणे लोकधारिणे स्तुतं कृतं त्वया तेन पापेन पुष्पमालिकायामि। आयुष्काव्यं श्रीमहामृत्युञ्जय स्तोत्रविभटनासोजकृष्णे। ॐ भगवते नमः। ॐ भगवते नमः। ॐ सकलतत्त्वात्मकाय नमः। ॐ सर्वमन्त्ररूपाय नमः। ॐ सर्वयत्राधिष्ठिताय नमः। ॐ तन्त्रस्वरूपाय नमः। ॐ तत्त्वविदूराय नमः। ॐ ब्रह्मरुद्रावतारिणे नमः। ॐ नीलकण्ठाय नमः। ॐ पार्वतीप्रियाय नमः। ॐ सौम्यसूर्याग्निलोचनाय नमः। ॐ भस्मोद्धूलितविग्रहाय नमः। ॐ महामणिकमण महामकुटधारणाय नमः। ॐ माणिक्यभूषिताय नमः। ॐ सृष्टिप्रलयकाल रुद्रावताराय नमः। ॐ दक्षाध्वर ध्वंसकाय नमः। ॐ महाकामभेदाय नमः। ॐ मूलाधारैकनिलयाय नमः। ॐ तत्त्वातीताय नमः। ॐ गङ्गाधराय नमः। ॐ सर्वदेवादिदेवाय नमः। ॐ वेदान्तसाराय नमः। ॐ वेदान्ताय नमः। ॐ अनेकवैभवाननाय नमः। ॐ अनन्ताय नमः। ॐ नागपुरभूषणाय नमः। ॐ अनन्तरूपाय नमः। ॐ चिदाकाशाय नमः। ॐ आकाशादिस्वरूपाय नमः। ॐ ग्रहनक्षत्रमालये नमः। ॐ सकलाय नमः। ॐ कलङ्करहिताय नमः। ॐ सकलोकैककर्त्रे नमः। ॐ सकललोकैभर्त्रे नमः। ॐ सकललोकैकसंहर्त्रे नमः। ॐ सकलनिगममुख्याय नमः। ॐ सकलवेदान्तपारकाय नमः। ॐ सकललोकैकवरप्रदाय नमः। ॐ सकललोकैकशङ्कराय नमः। ॐ शशाङ्कशेखराय नमः। ॐ शाश्वतनिजावासाय नमः। ॐ वीरावासाय नमः। ॐ निरामयाय नमः। ॐ निर्लोभाय नमः। ॐ निर्मोहाय नमः। ॐ निर्मदाय नमः। ॐ निश्चिन्ताय नमः। ॐ निरहङ्काराय नमः। ॐ निराकुलाय नमः। ॐ निष्कलङ्काय नमः। ॐ निर्गुणाय नमः। ॐ निष्कामाय नमः। ॐ निरुपप्लवाय नमः। ॐ निरवद्याय नमः। ॐ निरन्तराय नमः। ॐ निष्कारणाय नमः। ॐ निरातङ्काय नमः। ॐ निष्प्रपञ्चाय नमः। ॐ निस्सङ्गाय नमः। ॐ निर्धन्ताय नमः। ॐ निराधाराय नमः। ॐ निरोगाय नमः। ॐ निष्क्रोधाय नमः। ॐ निर्गमाय नमः। ॐ निर्भयाय नमः। ॐ निर्विकल्पाय नमः। ॐ निर्भेदाय नमः। ॐ निष्क्रियाय नमः। ॐ निष्फलाय नमः। ॐ निस्संशयाय नमः। ॐ निरञ्जनाय नमः। ॐ निरपराधिरूप विभवाय नमः। ॐ नित्यशुद्धबुद्धपरिपूर्णाय नमः। ॐ नित्याय नमः। ॐ शुद्धाय नमः। ॐ बुद्धाय नमः। ॐ परिपूर्णाय नमः। ॐ सच्चिदानन्दाय नमः। ॐ अदृश्याय नमः। ॐ परमशान्तस्वरूपाय नमः। ॐ तेजोरूपाय नमः। ॐ तेजोमयाय नमः। ॐ महारौद्राय नमः। ॐ भद्रावतारिणे नमः। ॐ महाभैरवाय नमः। ॐ कल्पाकराय नमः। ॐ कपालमालधराय नमः। ॐ पुस्तकाय नमः। ॐ खड्गपाशाङ्कुटराय नमः। ॐ कमलत्रिशूलजपधराय नमः। ॐ बाणपराशक्तिपादाय नमः। ॐ धूमवसधराय नमः। ॐ भक्तिसपद परिशुद्धधराय नमः। ओम भुषण्डीत विघ्नाय नमः। ओम भुषण्डीत दशाकायिताय नमः। ओम भीषणकरसहस्रमुखाय नमः। ओम विकटाटहास निस्सरेताय नमः। ओम ब्रह्माण्डमण्डलाय नमः। ओम नागेन्द्रकुण्डलाय नमः। ओम नागेन्द्रहाराय नमः। ओम नागेन्द्रहाराय नमः। ओम नागेन्द्रकर्मधराय नमः। ओम नागेन्द्राभरणाय नमः। ओम त्र्यम्बकाय नमः। ओम त्रिपुरान्तकाय नमः। ओम विरूपाक्षाय नमः। ओम विश्वेश्वराय नमः। ओम विश्वरूपये नमः। ओम विश्वलोकाय नमः। ओम मृत्युञ्जयाय नमः। अतः महामृत्युञ्जयाष्टोत्तरपठनाम पूजां समर्पयामि। ओम प्राणाय स्वाहा, ओम प्राणाय स्वाहा, ओम व्यानाय स्वाहा, ओम उदानाय स्वाहा, ओम समानाय स्वाहा, ओम देवदेव जगन्नाथ भक्तवत्सलमाधव अलंकाराधनां देवेश सर्वैश्च पूर्वैराचार्यैः तत्रदायास्तु मङ्गलम्।